पञ्चचत्वारिंशः सर्गः वानरबलप्रस्थानम् सर्वांश्चाहूय सुग्रीवः प्लवगान् प्लवगर्षभः पुनस्तानब्रवीद्भूयः रामकार्यार्थसिद्धये एवमेतद्विजेतव्यम् यन्मया परिकीर्तितम् तदुग्रशासनं भर्तुः विज्ञाय हरिपुङ्गवाः शलभा इव सञ्चाद्य मेदिनीं सम्प्रतस्थिरे रामप्रस्रवणे तस्मिन् न्यवसत् सह लक्ष्मणः प्रतीक्षमाणस्तं मासं यः सीताधिगमे कृतः उत्तरां तु दिशं रम्यां गिरिराजसमावृतां प्रतस्थे हरिभिर्वीरः हरिशतबलिस्तदा पूर्वां दिशं प्रतिययौ विनतो हरियूथपः ताराङ्गदादिसहितः प्लवगपवनात्मजः अगस्त्यचरितामाशां दक्षिणां हरियूथपः पश्चिमां तु दिशं घोरां सुषेण प्लवगेश्वरः प्रतस्थे हरिशार्दूलः भृशं वरुणपालितां ततः सर्वादिशो राजा चोदयित्वा यथा तथं कपिसेनापतीन् मुख्यान् मुमोद सुखितः सुखम् एवं संचोदिता सर्वे राज्ञा वानरयूथपाः स्वां स्वां दिशमभिप्रेत्य त्वरिता सम्प्रतस्थिरे आनयिष्यामहे सीतां हनिष्यामश्च रावणं नदन्तश्चोन्नदन्तश्च गर्जन्तश्च प्लवङ्गमाः श्वेलन्तो धावमानाश्च विनदन्तो महाबलाः अहमेको हनिष्यामि प्राप्तं रावणमाहवे ततश्चोन्मथ्य सहसा हरिष्ये जनकात्मजां पेपमानां श्रमेणाद्य भवद्भिस्थीयतामिति एक एव हरिष्यामि पातालादपि जानकीं विमतिष्याम्यहं वृक्षान् पातयिष्याम्यहं गिरीन् धरणीं धारयिष्यामि क्षोभयिष्यामि सागरान् अहं योजनसङ्ख्यायाः प्लविता नात्र संशयः शतं योजनसङ्ख्यायाः शतं समधिकं ह्यहं भूतले सागरे वापि शैलेषु च वनेषु च पातालस्यापि वा मध्ये न मामाच्छिद्यते गतिः इत्येकैकं तदा तत्र वानरा बलदर्पिताः ऊचुश्च वचनं तत्र हरिराजस्य सन्निधौ इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे वानरबलप्रस्थानं नाम पञ्चचत्वारिंशत् सर्गः।